दर्शनं स्वामिनारायणं भजे भक्तभावविभावितं स्वामिनारायणं भजे वेदवेदान्तसंस्तुतं स्वामिनारायणं भजे सर्वशास्त्रसमर्थितं स्वामिनारायणं भजे नित्यनिर्मलतेजसं वित्तदीपशतार्चितं कुसुमवृष्टिविलासिनं प्रेमरसामृतसञ्चितम् स्वामिनारायणं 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 निवासिनं स्वामिनारायणं भजे कमललोचनलोभनं स्वामिनारायणं भजे अक्षरातीतमाक्षरं स्वामिनारायणं भजे परमव्योमसमाश्रितं स्वामिनारायणं भजे गाननृत्यविलासिनं कीर्तनध्वनिभासुरं परमानन्ददायिनं आनन्दघनमव्ययम् स्वामिनारायणं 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 सच्चिदानन्दविग्रहं स्वामिनारायणं भजे मुक्तमण्डलसंस्थितं स्वामिनारायणं भजे शान्तचित्तविहारिणं स्वामिनारायणं भजे ज्ञानमार्गप्रदर्शकं स्वामिनारायणं भजे लीलामानुष्यविग्रहं सर्वलोकमहेश्वरं गुरुपरम्परासेवितं ज्ञानवल्लभवल्लभम् स्वामिनारायणं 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 वन्देऽहं पुरुषोत्तमं हरिवरं दिव्याकृतिं स्वामिनं रामानन्दमुनिं नमामि सदयं लोकश्रुतं ज्ञानदम् मुक्तानन्दमुनिं महागुणनिधिं चाधारनन्दाभिधम् नौमीड्यं च हरिप्रियं श्रुतिनिधिं वैकुण्ठपादाभिधम् श्रीनारायणसंज्ञकं मुनिवरं सम्भावये सद्गुरुं श्रीमन्नन्दकिशोरदासमनघं शान्तस्वरूपं मुदा वन्दे मोक्षप्रदायिनं गुरुवरं मुक्तान्वयावर्धकं यत्पादाश्रयवर्मणा प्रतिपदं धन्य